दशरथकृतं शनिस्तोत्रम् प्रसन्नो यदि मे सौरे एकश्चास्तु वरः परः रोहिणीं भेदयित्वा तु न गन्तव्यं कदाचनः सरितः सागरा यावद्यावचन्द्रार्त्मे दिने याचितं तु महासौरे अन्यमिच्छामयहं एवमस्तु शनि प्रोक्तं वरलब्धवा तु शाश्वतं प्राप एवं तु वरं राजा कृतकृत्यो भव तदा पुनरेवावरितुष्टो वरं वरं सुव्रत नमः कृष्णाय नीलाय क्षितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वह नमः नमो निर्मासदेहाय दीर्घ शूजटा चमो शुष्कोदर शुष्कोदर्भयाकृते नम पुष्क स्थूल रोमने थवे नम नमो दीर्घाय शुष्काय कालद नमोस्तुते नमस्ते कोटराक्षा दूरनरीक्षा वे नम नमो घोराय रौद्रा भीषणाय कपालिने नमस्ते सर्वक्षा बलिमुख नमोस्तु ते सूर्यपुत्र नमस्ते स्तो भास्कर भेदा दृष्टे नमस्ते स्तो, संवर्तक नमोस्तु नमो मंद गेतुभ्य नमस्त तप्सादग्धदेहाय नित्यं योगरताय च नमो नित्यं क्षुदार्ताय अतृप्ताय च वै नमः ज्ञानचक्षुर्नमस्तेऽस्तु कश्यपात्मज्सूनवे तुष्टो ददासि वैराज्यं रुष्टो हर्षितक्षणाद्देवासुर्मनुष्यांश्च सिद्धविद्यादरो रगास्तव्याविलोकिताः सर्वे नाशं यान्ते समूलतः प्रसाद प्रसादु मेसौरे वारदोभव भास्कर ग्रहराजो महाबला प्रसन्नो यदि मेसोरे वरम देंहि ममे तम अदय प्रवृत्त पिंगाक्ष पीड़ा देय नक दशरथ शनि शनिस्त्रोत्र संपूर्ण